श्रीदारिद्र्यदहन शिवस्तोत्र विश्वेश्वराय नरकार्णवतारणाय कर्णामृताय शशिशेखरधारणाय कर्पूरकान्तिधवलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय गौरीप्रियाय रजनीशकलाधराय कालान्तकाय भुजगाधिपकङ्कणाय गंगाधराय गजराज विमर्दनाय दारिद्र्यदुःखदहनाय नमः शिवाय भक्तिप्रियाय भवरोगभयापहाय उग्राय दुर्गभवसागरतारणाय ज्योतिर्मयाय गुणनाम सुनृत्यकाय दारिद्र्यदुःखदहनाय नमः शिवाय चरमंबराय शवभस्मविलेपनाय भालेक्षणाय मणिकुण्डलमण्डिताय मञ्जीरपादयुगलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय पंचाननाय फणिराजविभूषणाय हेमांशुकाय भुवनत्रयमण्डिताय आनन्दभूमिवरदाय तमोमयाय दारिद्र्यदुःखदहनाय नमः शिवाय भानुप्रियाय भवसागरतारणाय कालान्तकाय कमलासनपूजिताय नेत्रत्रयाय शुभलक्षणलक्षिताय दारिद्र्यदुःखदहनाय नमः शिवाय रामप्रियाय रघुनाथवरप्रदाय नागप्रियाय नरकार्णवतारणाय पुण्येषु पुण्यभरिताय सुरार्चिताय दारिद्र्यदुःखदहनाय नमः शिवाय मुक्तेश्वराय फलदाय गणेश्वराय गीतप्रियाय वृषभेश्वर वाहनाय मातंगचरमवसनाय महेश्वराय दारिद्र्यदुःखदहनाय नमः शिवाय वसिष्ठेन कृतं स्तोत्रं सर्वरोगनिवारणं सर्वसम्पत्करं शीघ्रं पुत्रपौत्रादिवर्धनं त्रिसन्ध्यं यः पठे नित्यं स हि स्वर्गमवाप्नुयात्। श्रीमहामृत्युञ्जय कवच श्रीदेव्योवाच भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय। श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत तथैव सर्वदिक्पाला अमरात्वमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुधाहृतन् मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्टे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं नाभिमुर्वारुकमिव पातु मां पार्वतीपतिः वन्दनादूरयुग्मं मे पातु वामाङ्गशासनः मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः जङ्घायुग्मं च मुक्षीय पातु मां चन्द्रशेखरः मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः प्रसव मे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भुः सर्वापद्विनिवारणः वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः कपरदी पातु कौबेर्या मैशान्यामीश्वरोऽवतु ईशानः सलिले पाया दघोरः पातु कानने अंतरिक्षे वामदेवः पायात् तत्पुरुषो भुवि
श्रीकण्ठः शयने पातु भोजने नीललोहितः गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्यमायुरारोग्यदायकं त्रिसन्ध्यं यः पठेदेतन् मृत्यु तस्य न विद्यते लिखितं भूर्जपत्रे तु य इदं मे व्याधरायेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यश्चैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ते तस्य दर्शनात् उपग्रहाश्चैव मारी भयं चौराविचारिणः इदं कवचमायुष्यं कथितं तव सुन्दरी न दातव्यं प्रयत्नेन न प्रकाश्यं कदाचन। श्रीरुद्रविभूतिस्तोत्र। नमः शिवाय रुद्राय कद्रुद्राय प्रचेतसे मीढुष्टमाय सर्वाय शिपिविष्टाय रंहसे नमस्ते कालकालाय नमस्ते रुद्रमन्यवे नमः शिवाय रुद्राय शंकराय शिवाय ते उग्रोऽसि सर्वभूतानां नियन्तासि शिवोऽसि नः नमः शिवाय शर्वाय शंकरायार्तिहारिणे ग्रहाधिपत्ये भगवान् नव्यसिञ्चद्दिवाकरं वृक्षाणाम् ओषधीनां च सोमं ब्रह्मा प्रजापतिः अपां च वरुणं देवं धनानां यक्षपुङ्गवम् आदित्यानां तथा विष्णुं वसूनां पावकं तथा प्रजापतीनां दक्षं च मरुतां शक्रमेव च दैत्यानां दानवानां च प्रह्लादं दैत्यपुङ्गवं धर्मं पितॄणामधिपं नैऋतिं पिशितासिनां रुद्रं पशूनां भूतानां नन्दीनां गणनायकं वीराणां वीरभद्रं च पिशाचानां भयङ्करं मातॄणां चैव चामुण्डां सर्वदेव नमस्कृतां रुद्राणां देवदेवेशं नीललोहितमीश्वरं विघ्नानां योमजं देवं गजास्यं तु विनायकं स्त्रीणां देवीं उमादेवीं वचसां च सरस्वतीं विष्णुं मायाविनां चैव स्वत्मानां जगतां तथा हिमवन्तं गिरीणां तु नदीनां चैव जाह्नवीं समुद्राणां च सर्वेषां अधिपं पयसां निधिं वृक्षाणां चैव चाश्वत्थं प्लक्ष्यं च प्रपितामहः गन्धर्व विद्याधर किन्नराणां मीशं पुनश्चित्ररथं चकार नागाधिपं वासुकिमुग्रवीर्यं सर्पाधिपं तक्षकमुग्रवीर्यं दिग्वारणानामधिपं चकार गजेन्द्रमेरावतमुग्रवीर्यं सुपर्णमीशं पततामथाश्व राजानुमुच्छ्रवसं चकार सिंहं मृगाणां वृषभं गावां च मृगाधिपानां शरभं चकार सेनाधिपानां गुहमप्रमेयं श्रुतिस्मृतीनां लकुलीशमीशम् अभ्यसिच्यत्सुधर्माणं तथा शङ्खपदं दिशां केतुमन्तं क्रमेणैव हेमरोमाणमेव च पृथिव्यां पृथुमीशानं सर्वेषां तु महेश्वरं चतुर्मूर्तिषु सर्वज्ञं शङ्करं वृषभध्वज विश्वेश्वराय नरकार्णवतारणाय कर्णामृताय शशिशेखरधारणाय कर्पूरकान्तिधवलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय गौरीप्रियाय रजनीशकलाधराय कालान्तकाय भुजगाधिपकङ्कणाय गंगाधराय गजराज विमर्दनाय दारिद्र्यदुःखदहनाय नमः शिवाय भक्तिप्रियाय भवरोगभयापहाय
उग्राय दुर्गभवसागरतारणाय ज्योतिर्मयाय गुणनाम सुनृत्यकाय दारिद्र्यदुःखदहनाय नमः शिवाय चरमंबराय शवभस्मविलेपनाय भालेक्षणाय मणिकुण्डलमण्डिताय मञ्जीरपादयुगलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय पंचाननाय फणिराजविभूषणाय हेमांशुकाय भुवनत्रयमण्डिताय आनन्दभूमिवरदाय तमोमयाय दारिद्र्यदुःखदहनाय नमः शिवाय भानुप्रियाय भवसागरतारणाय कालान्तकाय कमलासनपूजिताय नेत्रत्रयाय शुभलक्षणलक्षिताय दारिद्र्यदुःखदहनाय नमः शिवाय रामप्रियाय रघुनाथवरप्रदाय नागप्रियाय नरकार्णवतारणाय पुण्येषु पुण्यभरिताय सुरार्चिताय दारिद्र्यदुःखदहनाय नमः शिवाय मुक्तेश्वराय फलदाय गणेश्वराय गीतप्रियाय वृषभेश्वरवाहनाय मातङ्गचरमवसनाय महेश्वराय दारिद्र्यदुःखदहनाय नमः शिवाय वसिष्ठेन कृतं स्तोत्रं सर्वरोगनिवारणं सर्वसम्पत्करं शीघ्रं पुत्रपौत्रादिवर्धनं त्रिसन्ध्यं यः पठे नित्यं स हि स्वर्गमवाप्नुयात्। श्रीमहामृत्युञ्जय कवच श्रीदेव्योवाच भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय। श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत तथैव सर्वदिक्पाला अमरात्वमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुधाहृतन् मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्टे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं नाभिमुर्वारुकमिव पातु मां पार्वतीपतिः वन्दनादूरयुग्मं मे पातु वामाङ्गशासनः मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः जङ्घायुग्मं च मुक्षीय पातु मां चन्द्रशेखरः मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः प्रसव मे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भुः सर्वापद्विनिवारणः वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः कपरदी पातु कौबेर्या मैशान्यामीश्वरोऽवतु ईशानः सलिले पाया दघोरः पातु कानने अंतरिक्षे वामदेवः पायात्तत्पुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्यमायुरारोग्यदायकं त्रिसन्ध्यं यः पठेदेतन् मृत्यु तस्य न विद्यते लिखितं भूर्जपत्रे तु य इदं मे व्याधरायेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः
डाकिन्यश्चैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ते तस्य दर्शनात् उपग्रहाश्चैव मारी भयं चौराविचारिणः इदं कवचमायुष्यं कथितं तव सुन्दरी न दातव्यं प्रयत्नेन न प्रकाश्यं कदाचन। श्रीरुद्रविभूतिस्तोत्र। नमः शिवाय रुद्राय कद्रुद्राय प्रचेतसे मीढुष्टमाय सर्वाय शिपिविष्टाय रंहसे नमस्ते कालकालाय नमस्ते रुद्रमन्यवे नमः शिवाय रुद्राय शंकराय शिवाय ते उग्रोऽसि सर्वभूतानां नियन्तासि शिवोऽसि नः नमः शिवाय शर्वाय शंकरायार्तिहारिणे ग्रहाधिपत्ये भगवान् नव्यसिञ्चद्दिवाकरम् वृक्षाणाम् ओषधीनां च सोमं ब्रह्मा प्रजापतिः अपां च वरुणं देवं धनानां यक्षपुङ्गवम् आदित्यानां तथा विष्णुं वसूनां पावकं तथा प्रजापतीनां दक्षं च मरुतां शक्रमेव च दैत्यानां दानवानां च प्रह्लादं दैत्यपुङ्गवं धर्मं पितॄणामधिपं नैऋतिं पिशितासिनां रुद्रं पशूनां भूतानां नन्दीनां गणनायकं वीराणां वीरभद्रं च पिशाचानां भयङ्करं मातॄणां चैव चामुण्डां सर्वदेव नमस्कृतां रुद्राणां देवदेवेशं नीललोहितमीश्वरं विघ्नानां योमजमदेवं गजास्यं तु विनायकं स्त्रीणां देवीम् उमादेवीं वचसां च सरस्वतीं विष्णुं मायाविनां चैव स्वत्मानां जगतां तथा हिमवन्तं गिरीणां तु नदीनां चैव जाह्नवीं समुद्राणां च सर्वेषाम् अधिपं पयसां निधिं वृक्षाणां चैव चाश्वत्थं प्लक्ष्यं च प्रपितामहः गन्धर्व विद्याधर किन्नराणां मीशं पुनश्चित्ररथं चकार नागाधिपं वासुकिमुग्रवीर्यं सर्पाधिपं तक्षकमुग्रवीर्यं दिग्वारणानामधिपं चकार गजेन्द्रमेरावतमुग्रवीर्यं सुपर्णमीशं पततामथाश्व राजानुमुच्छ्रवसं चकार सिंहं मृगाणां वृषभं गावां च मृगाधिपानां शरभं चकार सेनाधिपानां गुहमप्रमेयं श्रुतिस्मृतीनां लकुलीशमीशम् अभ्यसिच्यत्सुधर्माणं तथा शङ्खपदं दिशां केतुमन्तं क्रमेणैव हेमरोमाणमेव च पृथिव्यां पृथुमीशानं सर्वेषां तु महेश्वरं चतुर्मूर्तिषु सर्वज्ञं शङ्करं वृषभध्वज विश्वेश्वराय नरकार्णवतारणाय कर्णामृताय शशिशेखरधारणाय कर्पूरकान्तिधवलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय गौरीप्रियाय रजनीशकलाधराय कालान्तकाय भुजगाधिपकङ्कणाय गंगाधराय गजराज विमर्दनाय दारिद्र्यदुःखदहनाय नमः शिवाय भक्तिप्रियाय भवरोगभयापहाय उग्राय दुर्गभवसागरतारणाय ज्योतिर्मयाय गुणनाम सुनृत्यकाय दारिद्र्यदुःखदहनाय नमः शिवाय चरमंबराय शवभस्मविलेपनाय भालेक्षणाय मणिकुण्डलमण्डिताय मञ्जीरपादयुगलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय पंचाननाय फणिराजविभूषणाय हेमांशुकाय भुवनत्रयमण्डिताय
आनन्दभूमिवरदाय तमोमयाय दारिद्र्यदुःखदहनाय नमः शिवाय भानुप्रियाय भवसागरतारणाय कालान्तकाय कमलासनपूजिताय नेत्रत्रयाय शुभलक्षणलक्षिताय दारिद्र्यदुःखदहनाय नमः शिवाय रामप्रियाय रघुनाथवरप्रदाय नागप्रियाय नरकार्णवतारणाय पुण्येषु पुण्यभरिताय सुरार्चिताय दारिद्र्यदुःखदहनाय नमः शिवाय मुक्तेश्वराय फलदाय गणेश्वराय गीतप्रियाय वृषभेश्वर वाहनाय मातङ्गचरमवसनाय महेश्वराय दारिद्र्यदुःखदहनाय नमः शिवाय वसिष्ठेन कृतं स्तोत्रं सर्वरोगनिवारणं सर्वसम्पत्करं शीघ्रं पुत्रपौत्रादिवर्धनं त्रिसन्ध्यं यः पठे नित्यं स हि स्वर्गमवाप्नुयात्। श्रीमहामृत्युञ्जय कवच श्रीदेव्योवाच भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय। श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत तथैव सर्वदिक्पाला अमरात्वमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुधाहृतन् मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्टे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं नाभिमुर्वारुकमिव पातु मां पार्वतीपतिः वन्दनादूरयुग्मं मे पातु वामाङ्गशासनः मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः जङ्घायुग्मं च मुक्षीय पातु मां चन्द्रशेखरः मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः प्रसव मे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भुः सर्वापद्विनिवारणः वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः कपरदी पातु कौबेर्या मैशान्यामीश्वरोऽवतु ईशानः सलिले पाया दघोरः पातु कानने अंतरिक्षे वामदेवः पायात्तत्पुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्यमायुरारोग्यदायकं त्रिसन्ध्यं यः पठेदेतन् मृत्यु तस्य न विद्यते लिखितं भूर्जपत्रे तु य इदं मे व्याधरायेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यश्चैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ते तस्य दर्शनात् उपग्रहाश्चैव मारी भयं चौराभिचारिणः इदं कवचमायुष्यं कथितं तव सुन्दरी न दातव्यं प्रयत्नेन न प्रकाश्यं कदाचन। श्रीरुद्रविभूतिस्तोत्रम् नमः शिवाय रुद्राय कद्रुद्राय प्रचेतसे मेढुष्टमाय सर्वाय शिपिविष्टाय रंहसे नमस्ते कालकालाय नमस्ते रुद्रमन्यवे
नमः शिवाय रुद्राय शंकराय शिवाय ते उग्रोऽसि सर्वभूतानां नियंतासि शिवोऽसि नः नमः शिवाय शर्वाय शंकरायार्तिहारिणे ग्रहाधिपत्ये भगवान् नव्यसिंचद्दिवाकरं वृक्षाणाम् ओषधीनां च सोमं ब्रह्मा प्रजापतिः अपां च वरुणं देवं धनानां यक्षपुङ्गवम् आदित्यानां तथा विष्णुं वसूनां पावकं तथा प्रजापतीनां दक्षं च मरुतां शक्रमेव च दैत्यानां दानवानां च प्रह्लादं दैत्यपुङ्गवं धर्मं पितॄणामधिपं नैऋतिं पिशितासिनां रुद्रं पशूनां भूतानां नन्दीनां गणनायकं वीराणां वीरभद्रं च पिशाचानां भयङ्करं मातॄणां चैव चामुण्डां सर्वदेव नमस्कृतां रुद्राणां देवदेवेशं नीललोहितमीश्वरं विघ्नानां योमजं देवं गजास्यं तु विनायकं स्त्रीणां देवीम् उमादेवीं वचसां च सरस्वतीं विष्णुं मायाविनां चैव स्वत्मानां जगतां तथा हिमवन्तं गिरीणां तु नदीनां चैव जाह्नवीं समुद्राणां च सर्वेषां अधिपं पयसां निधिं वृक्षाणां चैव चाश्वत्थं प्लक्ष्यं च प्रपितामहः गन्धर्व विद्याधर किन्नराणां मीशं पुनश्चित्ररथं चकार नागाधिपं वासुकिमुग्रवीर्यं सर्पाधिपं तक्षकमुग्रवीर्यं दिग्वारणानामधिपं चकार गजेन्द्रमेरावतमुग्रवीर्यं सुपर्णमीशं पततामथाश्व राजानुमुच्छ्रवसं चकार सिंहं मृगाणां वृषभं गावां च मृगाधिपानां शरभं चकार सेनाधिपानां गुहमप्रमेयं श्रुतिस्मृतीनां लकुलीशमीशम् अभ्यसिच्यत्सुधर्माणं तथा शङ्खपदं दिशां केतुमन्तं क्रमेणैव हेमरोमाणमेव च पृथिव्यां पृथुमीशानं सर्वेषां तु महेश्वरं चतुर्मूर्तिषु सर्वज्ञं शङ्करं वृषभध्वज विश्वेश्वराय नरकार्णवतारणाय कर्णामृताय शशिशेखरधारणाय कर्पूरकान्तिधवलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय गौरीप्रियाय रजनीशकलाधराय कालान्तकाय भुजगाधिपकङ्कणाय गंगाधराय गजराज विमर्दनाय दारिद्र्यदुःखदहनाय नमः शिवाय भक्तिप्रियाय भवरोगभयापहाय उग्राय दुर्गभवसागरतारणाय ज्योतिर्मयाय गुणनाम सुनृत्यकाय दारिद्र्यदुःखदहनाय नमः शिवाय चरमंबराय शवभस्मविलेपनाय भालेक्षणाय मणिकुण्डलमण्डिताय मञ्जीरपादयुगलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय पञ्चाननाय फणिराजविभूषणाय हेमांशुकाय भुवनत्रयमण्डिताय आनन्दभूमिवरदाय तमोमयाय दारिद्र्यदुःखदहनाय नमः शिवाय भानुप्रियाय भवसागरतारणाय कालान्तकाय कमलासनपूजिताय नेत्रत्रयाय शुभलक्षणलक्षिताय दारिद्र्यदुःखदहनाय नमः शिवाय रामप्रियाय रघुनाथवरप्रदाय नागप्रियाय नरकार्णवतारणाय पुण्येषु पुण्यभरिताय सुरार्चिताय
दारिद्र्य दुःख दहनाय नमः शिवाय मुक्तेश्वराय फलदाय गणेश्वराय गीतप्रियाय वृषभेश्वर वाहनाय मातंगचरमवसनाय महेश्वराय दारिद्र्य दुःख दहनाय नमः शिवाय वसिष्ठेन कृतं स्तोत्रं सर्वरोग निवारणं सर्वसंपत्करं शीघ्रं पुत्रपौत्रादिवर्धनं त्रिसन्ध्यं यः पठे नित्यं स हि स्वर्गमवाप्नुयात्। श्रीमहामृत्युञ्जय कवचं श्रीदेव्योवाच भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मकं मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय। श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत तथैव सर्वदिक्पाला अमरा त्वमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुधाहृतन् मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्टे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं नाभिमुर्वारुकमिव पातु मां पार्वतीपतिः वन्दनादूरयुग्मं मे पातु वामाङ्गशासनः मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः जङ्घायुग्मं च मुक्षीय पातु मां चन्द्रशेखरः मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः प्रसव मे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भुः सर्वापद्विनिवारणः वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः कपरदी पातु कौबेर्या मैशान्यामीश्वरोऽवतु ईशानः सलिले पाया दघोरः पातु कानने अंतरिक्षे वामदेवः पायात्तत्पुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्यमायुरारोग्यदायकं त्रिसन्ध्यं यः पठेदेतन् मृत्यु तस्य न विद्यते लिखितं भूर्जपत्रे तु य इदं मे व्याधरायेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यश्चैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ते तस्य दर्शनात् उपग्रहाश्चैव मारी भयं चौराविचारिणः इदं कवचमायुष्यं कथितं तव सुन्दरी न दातव्यं प्रयत्नेन न प्रकाश्यं कदाचन। श्रीरुद्रविभूतिस्तोत्रम् नमः शिवाय रुद्राय कद्रुद्राय प्रचेतसे मेढुष्टमाय सर्वाय शिपिविष्टाय रंहसे नमस्ते कालकालाय नमस्ते रुद्रमन्यवे नमः शिवाय रुद्राय शंकराय शिवाय ते उग्रोऽसि सर्वभूतानां नियन्तासि शिवोऽसि नः नमः शिवाय शर्वाय शंकरायार्तिहारिणे ग्रहाधिपत्ये भगवान् नव्यसिञ्चद्दिवाकरं वृक्षाणाम् ओषधीनां च सोमं ब्रह्मा प्रजापतिः अपां च वरुणं देवं धनानां यक्षपुङ्गवम् आदित्यानां तथा विष्णुं वसूनां पावकं तथा प्रजापतीनां दक्षं च
मरुतां शक्रमेव च दैत्यानां दानवानां च प्रह्लादं दैत्यपुङ्गवं धर्मं पितॄणामधिपं नैऋतिं पिशितासिनां रुद्रं पशूनां भूतानां नन्दीनां गणनायकं वीराणां वीरभद्रं च पिशाचानां भयङ्करं मातॄणां चैव चामुण्डां सर्वदेव नमस्कृतां रुद्राणां देवदेवेशं नीललोहितमीश्वरं विघ्नानां व्योमजं देवं गजास्यं तु विनायकं स्त्रीणां देवीं उमादेवीं वचसां च सरस्वतीं विष्णुं मायाविनां चैव स्वत्मानां जगतां तथा हिमवन्तं गिरीणां तु नदीनां चैव जाह्नवीं समुद्राणां च सर्वेषां अधिपं पयसां निधिं वृक्षाणां चैव चाश्वत्थं प्लक्ष्यं च प्रपितामहः गन्धर्व विद्याधर किन्नराणां मीशं पुनश्चित्ररथं चकार नागाधिपं वासुकिमुग्रवीर्यं सर्पाधिपं तक्षकमुग्रवीर्यं दिग्वारणानामधिपं चकार गजेन्द्रमेरावतमुग्रवीर्यं सुपर्णमीशं पततामथाश्व राजानुमुच्छेस्रवसं चकार सिंहं मृगाणां वृषभं गावां च मृगाधिपानां शरभं चकार सेनाधिपानां गुहमप्रमेयं श्रुतिस्मृतीनां लकुलीशमीशम् अभ्यसिच्यत् सुधर्माणं तथा शङ्खपदं दिशां केतुमन्तं क्रमेणैव हेमरोमाणमेव च पृथिव्यां पृथुमीशानं सर्वेषां तु महेश्वरं चतुर्मूर्तिषु सर्वज्ञं शङ्करं वृषभध्वज विश्वेश्वराय नरकार्णवतारणाय कर्णामृताय शशिशेखरधारणाय कर्पूरकान्तिधवलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय गौरीप्रियाय रजनीशकलाधराय कालान्तकाय भुजगाधिपकङ्कणाय गंगाधराय गजराज विमर्दनाय दारिद्र्यदुःखदहनाय नमः शिवाय भक्तिप्रियाय भवरोगभयापहाय उग्राय दुर्गभवसागरतारणाय ज्योतिर्मयाय गुणनाम सुनृत्यकाय दारिद्र्यदुःखदहनाय नमः शिवाय चरमंबराय शवभस्मविलेपनाय भालेक्षणाय मणिकुण्डलमण्डिताय मञ्जीरपादयुगलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय पञ्चाननाय फणिराजविभूषणाय हेमांशुकाय भुवनत्रयमण्डिताय आनन्दभूमिवरदाय तमोमयाय दारिद्र्यदुःखदहनाय नमः शिवाय भानुप्रियाय भवसागरतारणाय कालान्तकाय कमलासनपूजिताय नेत्रत्रयाय शुभलक्षणलक्षिताय दारिद्र्यदुःखदहनाय नमः शिवाय रामप्रियाय रघुनाथवरप्रदाय नागप्रियाय नरकार्णवतारणाय पुण्येषु पुण्यभरिताय सुरार्चिताय दारिद्र्यदुःखदहनाय नमः शिवाय मुक्तेश्वराय फलदाय गणेश्वराय गीतप्रियाय वृषभेश्वर वाहनाय मातंगचरमवसनाय महेश्वराय दारिद्र्यदुःखदहनाय नमः शिवाय वसिष्ठेन कृतं स्तोत्रं सर्वरोगनिवारणं सर्वसम्पत्करं शीघ्रं पुत्रपौत्रादिवर्धनं त्रिसन्ध्यं यः पठे नित्यं स हि स्वर्गमवाप्नुयात्। श्रीमहामृत्युञ्जय कवचम्।
श्रीदेव्योवाच भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय। श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत तथैव सर्वदिक्पाला अमरा त्वमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुधाहृतन् मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्टे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं नाभिमुर्वारुकमिव पातु मां पार्वतीपतिः वन्दनादूरयुग्मं मे पातु वामाङ्गशासनः मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः जङ्घायुग्मं च मुक्षीय पातु मां चन्द्रशेखरः मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः प्रसव मे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भुः सर्वापद्विनिवारणः वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः कपरदी पातु कौबेर्या मैशान्यामीश्वरोऽवतु ईशानः सलिले पाया दघोरः पातु कानने अंतरिक्षे वामदेवः पायात्तत्पुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्यमायुरारोग्यदायकं त्रिसन्ध्यं यः पठेदेतन् मृत्यु तस्य न विद्यते लिखितं भूर्जपत्रे तु य इदं मे व्याधरायेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यश्चैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ते तस्य दर्शनात् उपग्रहाश्चैव मारी भयं चौराविचारिणः इदं कवचमायुष्यं कथितं तव सुन्दरी न दातव्यं प्रयत्नेन न प्रकाश्यं कदाचन। श्रीरुद्रविभूतिस्तोत्रम् नमः शिवाय रुद्राय कद्रुद्राय प्रचेतसे मेढुष्टमाय सर्वाय शिपिविष्टाय रंहसे नमस्ते कालकालाय नमस्ते रुद्रमन्यवे नमः शिवाय रुद्राय शंकराय शिवाय ते उग्रोऽसि सर्वभूतानां नियन्तासि शिवोऽसि नः नमः शिवाय शर्वाय शंकरायार्तिहारिणे ग्रहाधिपत्ये भगवान् नव्यसिञ्चद्दिवाकरं वृक्षाणाम् ओषधीनां च सोमं ब्रह्मा प्रजापतिः अपां च वरुणं देवं धनानां यक्षपुङ्गवम् आदित्यानां तथा विष्णुं वसूनां पावकं तथा प्रजापतीनां दक्षं च मरुतां शक्रमेव च दैत्यानां दानवानां च प्रह्लादं दैत्यपुङ्गवं धर्मं पितॄणामधिपं नैऋतिं पिशितासिनां रुद्रं पशूनां भूतानां नन्दीनां गणनायकं वीराणां वीरभद्रं च पिशाचानां भयङ्करं मातॄणां चैव चामुण्डां सर्वदेव नमस्कृतां रुद्राणां देवदेवेशं नीललोहितमीश्वरं विघ्नानां व्योमजमदेवं गजास्यं तु विनायकं स्त्रीणां देवीं उमादेवीं वचसां च सरस्वतीं विष्णुं मायाविनां चैव
आत्मानां जगतां तथा हिमवन्तं गिरीणां तु नदीनां चैव जाह्नवीं समुद्राणां च सर्वेषां मधिपं पयसां निधिं वृक्षाणां चैव चाश्वत्थं प्लक्ष्यं च प्रपितामहः गन्धर्व विद्याधर किन्नराणां मीशं पुनश्चित्ररथं चकार नागाधिपं वासुकिमुग्रवीर्यं सर्पाधिपं तक्षकमुग्रवीर्यं दिग्वारणानामधिपं चकार गजेन्द्रमेरावतमुग्रवीर्यं सुपर्णमीशं पततामथाश्व राजानुमुच्छेस्रवसं चकार सिंहं मृगाणां वृषभं गावां च मृगाधिपानां शरभं चकार सेनाधिपानां गुहमप्रमेयं श्रुतिस्मृतीनां लकुलीशमीशम् अभ्यसिच्यत् सुधर्माणं तथा शङ्खपदं दिशां केतुमन्तं क्रमेणेव हेमरोमाणमेव च पृथिव्यां पृथुमीशानं सर्वेषां तु महेश्वरं चतुर्मूर्तिषु सर्वज्ञं शङ्करं वृषभध्वज विश्वेश्वराय नरकार्णवतारणाय कर्णामृताय शशिशेखरधारणाय कर्पूरकान्तिधवलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय गौरीप्रियाय रजनीशकलाधराय कालान्तकाय भुजगाधिपकङ्कणाय गंगाधराय गजराज विमर्दनाय दारिद्र्यदुःखदहनाय नमः शिवाय भक्तिप्रियाय भवरोगभयापहाय उग्राय दुर्गभवसागरतारणाय ज्योतिर्मयाय गुणनाम सुनृत्यकाय दारिद्र्यदुःखदहनाय नमः शिवाय चरमंबराय शवभस्मविलेपनाय भालेक्षणाय मणिकुण्डलमण्डिताय मञ्जीरपादयुगलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय पंचाननाय फणिराजविभूषणाय हेमांशुकाय भुवनत्रयमण्डिताय आनन्दभूमिवरदाय तमोमयाय दारिद्र्यदुःखदहनाय नमः शिवाय भानुप्रियाय भवसागरतारणाय कालान्तकाय कमलासनपूजिताय नेत्रत्रयाय शुभलक्षणलक्षिताय दारिद्र्यदुःखदहनाय नमः शिवाय रामप्रियाय रघुनाथवरप्रदाय नागप्रियाय नरकार्णवतारणाय पुण्येषु पुण्यभरिताय सुरार्चिताय दारिद्र्यदुःखदहनाय नमः शिवाय मुक्तेश्वराय फलदाय गणेश्वराय गीतप्रियाय वृषभेश्वर वाहनाय मातंगचरमवसनाय महेश्वराय दारिद्र्यदुःखदहनाय नमः शिवाय वसिष्ठेन कृतं स्तोत्रं सर्वरोगनिवारणं सर्वसम्पत्करं शीघ्रं पुत्रपौत्रादिवर्धनं त्रिसन्ध्यं यः पठे नित्यं स हि स्वर्गमवाप्नुयात्। श्रीमहामृत्युञ्जय कवचं श्रीदेव्योवाच भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मकं मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय। श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत तथैव सर्वदिक्पाला अमरात्वमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुधाहृतन् मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्टे
विनियोगः प्रकीर्तितः। ओम त्र्यंबकं मे शिरः पातु ललाटं मे यजामहे सुगंधिं पातु हृदयं जठरं पुष्टिवर्धनम्। नाभिमुर्वारुकमिव पातु मां पार्वती पतिः वन्दनादूरयुग्मं मे पातु वामाङ्गशासनः। मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः। जङ्घायुग्मं च मुक्षीय पातु मां चन्द्रशेखरः। मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः। प्रसव मे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः। ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः। अधः पातु सदा शम्भुः सर्वापद्विनिवारणः। वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः। कपरदी पातु कौबेर्या मैशान्यामीश्वरोऽवतु। ईशानः सलिले पाया दघोरः पातु कानने। अंतरिक्षे वामदेवः पायात् तत्पुरुषो भुवि। श्रीकण्ठः शयने पातु भोजने नीललोहितः। गमने त्र्यंबकः पातु सर्वकार्येषु भूपतिः। सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु। इति ते कथितं दिव्यं कवचं सर्वकामदं। सर्वरक्षाकरं सर्वग्रहपीडानिवारणं। दुःस्वप्ननाशनं पुण्यमायुरारोग्यदायकं। त्रिसन्ध्यं यः पठेदेतन् मृत्यु तस्य न विद्यते। लिखितं भूर्जपत्रे तु य इदं मे व्याधरायेत्। तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः। डाकिन्यश्चैव योगिन्यः सिद्धगन्धर्वराक्षसाः। बालग्रहादिदोषा हि नश्यन्ते तस्य दर्शनात्। उपग्रहाश्चैव मारी भयं चौराविचारिणः। इदं कवचमायुष्यं कथितं तव सुन्दरी। न दातव्यं प्रयत्नेन न प्रकाश्यं कदाचन। श्रीरुद्रविभूतिस्तोत्रम्। नमः शिवाय रुद्राय कद्रुद्राय प्रचेतसे। मेढुष्टमाय सर्वाय शिपिविष्टाय रंहसे। नमस्ते कालकालाय नमस्ते रुद्रमन्यवे। नमः शिवाय रुद्राय शंकराय शिवाय ते। उग्रोऽसि सर्वभूतानां नियन्तासि शिवोऽसि नः। नमः शिवाय शर्वाय शंकरायार्तिहारिणे। ग्रहाधिपत्ये भगवान् नव्यसिञ्चद्दिवाकरम्। वृक्षाणाम् ओषधीनां च सोमं ब्रह्मा प्रजापतिः। अपां च वरुणं देवं धनानां यक्षपुङ्गवम्। आदित्यानां तथा विष्णुं वसूनां पावकं तथा। प्रजापतीनां दक्षं च मरुतां शक्रमेव च। दैत्यानां दानवानां च प्रह्लादं दैत्यपुङ्गवं। धर्मं पितॄणामधिपं नैऋतिं पिशितासिनां। रुद्रं पशूनां भूतानां नन्दीनां गणनायकं। वीराणां वीरभद्रं च पिशाचानां भयङ्करं। मातॄणां चैव चामुण्डां सर्वदेव नमस्कृतां। रुद्राणां देवदेवेशं नीललोहितमीश्वरं। विघ्नानां योमजं देवं गजास्यं तु विनायकं। स्त्रीणां देवीं उमादेवीं वचसां च सरस्वतीं। विष्णुं मायाविनां चैव स्वत्मानां जगतां तथा। हिमवन्तं गिरीणां तु नदीनां चैव जाह्नवीं। समुद्राणां च सर्वेषां मधिपं पयसां निधिं। वृक्षाणां चैव चाश्वत्थं प्लक्ष्यं च प्रपितामहः। गन्धर्वविद्याधर किन्नराणां मीशं पुनश्चित्ररथं चकार। नागाधिपं वासुकिमुग्रवीर्यं सर्पाधिपं तक्षकमुग्रवीर्यं। दिग्वारणानामधिपं चकार
गजेन्द्रमेरावतमुग्रवीर्यं सुपर्णमीशं पततामथाश्व राजानुमुच्छ्रवसं चकार सिंहं मृगाणां वृषभं गावां च मृगाधिपानां शरभं चकार सेनाधिपानां गुहमप्रमेयं श्रुतिस्मृतीनां लकुलीशमीशम् अभ्यसिच्यत् सुधर्माणं तथा शङ्खपदं दिशां केतुमन्तं क्रमेणेव हेमरोमाणमेव च पृथिव्यां पृथुमीशानं सर्वेषां तु महेश्वरं चतुर्मूर्तिषु सर्वज्ञं शङ्करं वृषभध्वज